ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयम् इदानीं दशमाध्यायं पठामः। दशमाध्याये 30 तम श्लोकः पठितः। दशमाध्याये विषयः कः इति वयं सम्यक् जानीमः। दशमाध्याये सगुण साकार रूपाणि तत्र दर्शितानि श्रीकृष्णेन। ये जनाः उत्तमाधिकारिणः भवन्ति ते निर्गुण परमात्मानं ज्ञातुं प्रभवन्ति। श्रवण मनन निधिध्यासनैः गुरोः समीपं गत्वा गुरोः शुश्रूषय ज्ञानं प्राप्य ते सगुण निर्गुण ब्रह्माणं निर्गुण ब्रह्म चिन्तनं कर्तुं प्रभवन्ति। केचन जनाः सगुण निराकार उपासनं कर्तुम् अपि प्रभवन्ति। केचन जनाः उपासनामार्गेण गत्वा सगुण निराकार मार्गम् अनुतिष्ठन्ति। ये जनाः मन्दप्रज्ञाः भवन्ति, मन्दाधिकारिणः अथवा मन्दप्रज्ञाः भवन्ति, तेषां कृते प्राथमिक ये जनाः प्राथमिकदशायां सन्ति तेषां कृते अनेकानि रूपाणि उक्तानि। भूतभौतिकसृष्टयः इति वदामः खलु, भूतसृष्टि भौतिकसृष्टि इति, भूतसृष्टिः भौतिकसृष्टिः। भूतसृष्टिः इत्युक्ते पञ्चभूतानि सन्ति खलु, पृथिव्यावस्तेजो वायुराकाशः इति पञ्चभूतानि सन्ति, एवमेव नद्यः गिरयः एवमेव सूर्यः चन्द्रः इत्यादि सर्वमपि भूतसृष्टिः। भौतिकसृष्टि इत्युक्ते भूतेभ्यः जाताः भौतिकाः, अर्थात् रामः कृष्णः अन्यः नारदः वा मृगाणाञ्च मृगेन्द्रोऽहम् इत्यादि ये सर्वे प्राणिनः जाताः, सर्वे प्राणिनः यावन्ति प्राणिनः जाताः ते सर्वे अपि अत्र भौतिकसृष्टिः इति कोट्यां पतन्ति। एवम् उदाहरणतया अनन्तश्चास्मिनागानां भौतिकसृष्टिः, यमः संयमतामहं भौतिकसृष्टिः एव, सर्पाणामस्मि वासुकिः भौतिकसृष्टिरेव। एवम् अनन्तरं च ऐरावतगजेन्द्राणां देवर्षीणां च नारदः अश्वत्थसयोषाणाम् एतत् सर्वमपि भौतिकसृष्टिरेव। यज्ञानां जपयज्ञोऽस्मि, भूतसृष्टिः अपि न भौतिकसृष्टिः अपि न, परन्तु जपः इति कश्चित् धर्मः। अधुना एकत्रिंशत्तम श्लोके पवनः पवतामस्मि इति श्रीकृष्णः वदन्नस्ति। पवनः इत्युक्ते वायुः खलु, वायुः इति भूतसृष्टिः एव। एवं भूतसृष्टिः भौतिकसृष्टिः द्वयोः विषये यानि ये विषयास्सन्ति ते सर्वे अपि तेषु उत्कृष्टतमाः ये भवन्ति तान् स्वीकृत्य वयं परब्रह्मरूपेण वयम् उपासितुं शक्नुमः। एवं सर्वेषु भूतेषु यदा परमात्मानं द्रष्टुम् अस्माकम् अभ्यासः भवति शनैश्चनैः सर्वात्मभावः अपि मनुष्यस्य मनसि सिद्ध्यति इति अस्माकं ऋषीणां प्रणाली। एवं वयम् इदानीं पठामः दशमाध्यायम्। एवं दृष्ट्या वयं पठामः, अनेन दृष्ट्या अथवा एवं दृष्ट्या पठामः। इदानीं एकत्रिंशत्तमश्लोकः अस्माभिः द्रष्टव्यः। श्लोकं पठतु श्रीनिवास कृपया। तथैव आचार्य, पवनः पवतामस्मि रामः शस्त्रभृतां भृतामहं, शशाणाङ्करश्चास्मि स्रोतसामस्मि जाह्नवी। पवनः पवताम् अस्मि रामः शस्त्रभृताम् अहम्, शशाणां मकरः च अस्मि स्रोतसाम् अस्मि जाह्नवी इति पदविभागः। चत्वारि वाक्यानि सन्ति, पवताम् अहं पवनः अस्मि, शस्त्रभृताम् अहं रामः अस्मि, जशाणाम् अहं मकरः अस्मि, स्रोतसाम् अहं जाह्नवी अस्मि इत्येवं चत्वारि वाक्यानि सन्ति। अत्र विषय अत्र प्रथमं पश्यामः, पवनः पवतामस्मि। पवतां पवधातोः अर्थः कः? पवने इति
भूमि पावने इति धातु वर्तते भूमि भूम भूम पावने इति धातु अर्थात अस्मान् सर्वान् अपि पवित्री करोति इति तत्र गत्यर्थकः अपि वर्तते भवति गच्छति इत्यपि वर्तः अर्थः वर्तते तत्र अर्थद्वयम् अत्र दर्शितं व्याख्यातृभिः किं भवति गच्छति इति गत्यर्थं स्वीकुर्मः चेत् तत्र वेगवान् अत्यन्तं वेगेन गच्छति वायुवेगः मनोवेगः इति वयं शृणुमः खलु वयं पठामः अस्माकं पुस्तकेषु वायुवेगः वायुः वेगेन गच्छन् किं करोति वृक्षान्नपि उत्पाटयति वायुः एवं महान् शक्तिमान् वायुः एवं वेगवान् शक्तिमान् वायुः इति अत्र सोऽपि भगवतः विभूतिः इति भगवतः विभूतिरूपेण स्वीकर्तुं शक्नुमः एवमेव पवनः इत्युक्ते पवते अथवा पवित्रीकरोति इति अर्थं स्वीकुर्मः चेत् पवित्रीकरोति अथवा पवित्रीकरोति इति अर्थं स्वीकुर्मः चेत् वायुः यत्र दुर्गन्धः भवति दुर्गन्धं सर्वमपि अन्यत्र अपसारयित्वा कमपि प्रदेशं वा मनुष्यं वा तत्र वायुस्नानमित्यपि वर्तते मनुष्याणां विषये वायुस्नानं वर्तते आतपस्नानं वर्तते मृत्तिकास्नानं वर्तते जलस्नानं वर्तते एवम् अनेकानि स्नानानि उक्तानि खलु प्रायः षड्विधानि स्नानानि वा अस्माकं पुस्तकेषु वयं पश्यामः वायुस्नानमपि तत्र निश्चितमस्ति यथा शरीरे दुर्गन्धः वर्तते तदा वायोः वायुमध्ये वयं स्थिताः भवामः तदानीं शरीरस्य मलः अथवा दुर्गन्धः निर्गच्छति इति मलः न निर्गच्छति परन्तु दुर्गन्धः निर्गच्छति एवं वायुः अपि पवित्रीकरोति अग्निः अपि पवित्रीकरोति अत एव अग्नेः अपि नाम वर्तते पावकः इति वर्तते पावकः अत्र पवनः इत्यत्रापि अयमेव अर्थः पवित्रीकरोति इति अत्रापि अयमेव अर्थः पवनः वा वायुः वा जलं वा त्रीण्यपि पावकानि एव पावकानि इत्युक्ते पवित्र मनुष्यम् अथवा वस्तूनि पवित्रीकर्तुं प्रभवन्ति एतानि त्रीण्यपि एवं पवनः पवतामस्मि ऐदर् वायुः वेगवान् इत्यर्थः स्वीकर्तुं शक्नुमः अथवा पवित्रीकरोति इत्यपि अर्थं स्वीकर्तुं शक्नुमः अनन्तरं च अत्युत्तमं वाक्यं वर्तते रामः शस्त्रभृतामहं शस्त्रभृतां शस्त्रं बिभर्ति शस्त्रधारी भवति शस्त्रधारिणः अस्माकं परितः बहवः जनाः दृश्यन्ते शस्त्रधारिणः यदि वयं पोलीस् शाखायां पश्यामः सर्वे जनाः रैफल्स् इत्यादिकं स्वीकृत्य तत्र दृश्यन्ते एवं शस्त्रभृत् शस्त्रं बिभर्ति इति शस्त्रभृत् खलु शस्त्रं वहति शस्त्रं धृत्वा सर्वदा शस्त्रं धृत्वा एव गच्छति रामः अपि शस्त्रधारी यद्यपि रामः रामस्य विषये यदि वयं पश्यामः यदा रामः प्रायः चतुर्दशवर्षीयः अथवा द्वादशवर्षीयः वा चतुर्दशवर्षीयः वा आसीत् तदानीं वसिष्ठः किम् अकरोत् वसिष्ठः तस्मै वेदान्तशास्त्रम् अध्यापनं कृतवान् वेदान्तशास्त्रस्य अध्यापनम् अकरोत् वसिष्ठः सः ग्रन्थः एव योगवासिष्ठम् इति ग्रन्थः वर्तते खलु योगवासिष्ठम् इति ग्रन्थः यत् रामाय बोधितम् आसीत् तदेव ग्रन्थरूपेण यत् वयं पश्यामः तत् योगवासिष्ठम् इति अत्यन्तम् उत्कृष्टः ग्रन्थः वेदान्तशास्त्रस्य विषये मुख्यतः अद्वैतवेदान्तविषये अनेके विषयाः तत्र उक्ताः एवं श्रीरामः वेदान्तशास्त्रम् अधीतवान् गुरुमुखात् इति तत्र ज्ञायते अनन्तरं किं क्रियते यदा किं भवति यदा रामः लक्ष्मणः एते सर्वेपि ऊनषोडशवर्षीयाः ऊनषोडश मीन्स् नाट् इवन् 16 शार्ट् आफ् 16 इति ऊनषोडशवर्षीयः रामः आसीत् तदानीं विश्वामित्रः आगच्छति विश्वामित्रः आगत्य तं तत्र राक्षसाः यज्ञानां ध्वंसनं कुर्वन्तः सन्ति ते सर्वे अपि अपसारणीयाः इति अथवा हन्तव्याः इति वा रामं स्वीकृत्य गतवान् एतत् सर्वमपि सा कथा सम्पूर्णतया अस्मान् वयं जानीमः तां कथां तत्र किम् अस्ति
तत्र रामः शस्त्रहृत् अस्ति, रामः शस्त्रधारी वर्तते तत्र. परन्तु शस्त्रं कथं प्रयोक्तव्यं, कदा प्रयोक्तव्यं, कियान् दण्डः दातव्यः, यदि दण्ड यः कश्चित् अपराधी वर्तते, अपराधस्य अनुसारेण एव दण्डः दातव्यः. स्वल्पमपि स्वल्पम् अपराधं वर्तते चेत् महान् दण्डः न दातव्यः. दण्डपारुष्यम् इति वदन्ति. दण्डपारुष्यम् इत्युक्ते अल्पः अपराधः वर्तते, अल्पः अपराधस्य कृते, अल्पस्य अपराधस्य कृते महान् दण्डः राजा ददाति इति चेत् सः उत्तमः राजा न भवति. यावत् यावान् अपराधः भवति तावान् एव दण्डः तत्र दातव्यः भवति. एवं यदा मनुष्यः शस्त्रस्य प्राधान्यं न, तत्र शस्त्रं शस्त्रभृत् मनुष्यः यः वर्तते तस्य प्राधान्यं वर्तते, शस्त्रस्य प्राधान्यं न अत्र. शस्त्रभृत् द मेन् बिहैण्ड् द वेपन् इति वदामः अद्यत्वे. द मेन् वेपन् इस् नाट् इम्पार्टेण्ट् बट् द मेन् बिहैण्ड् द वेपन् इति वदामः. एवं रामः इत्युक्ते शस्त्रधारी, कथं तत्र शक्तिः प्रयोक्तव्या, शस्त्रस्य प्रयोगः कथं करणीयं, कियत्पर्यन्तं करणीयम् इत्येवम्. अत एव वयं पश्यामः तत्र ताटकां हन्तुं सः विश्वामित्रेण सह किञ्चिदिव वाग्विवादमपि करोति. एषा स्त्री कस्मात् कारणात् हन्तव्या, न हन्तव्या इत्यपि वदति. प्रथमं तत्र नासां छिनत्ति, नासिकां छिनत्ति, कर्णौ छिनत्ति. सः रामः चिन्तयति, सा अपगच्छेत् इति चिन्तयति. परन्तु सा न अपगच्छति, सा पुनः तेषाम् उपरि आपतति. यदा सा उपरि आपतति तदानीमेव अनन्यगतिकय रामेण किं करणीयमासीत्, शस्त्रस्य प्रयोगः करणीयः आसीत्. एवमेव मारीचस्य विषये अपि, मारीचसुबाहु तेषां तयोः अनुचराः सर्वे अपि यदा यज्ञकुण्डे मलादिकं स्थापयन्ति स्म तदानीं रामः किं कृतवान्, प्रथमं मारीचं शस्त्रं प्रयुज्य किं कृतवान्, दूरम् अक्षिपत्, दूरे अक्षिपत्, बहु दूरं दत्त्वा तद् गत्वा सः पतितवान्. तद्दृष्ट्वापि यदा सुबाहुः तत् समीपम् आगतः, तदानीं रामेण तत्र अगतिकगत्या किं करणीयमासीत्, बाणस्य प्रयोगः करणीयः आसीत्. सुबाहुः तत्रैव मारितो भवति, मारितो पतति. एवं शस्त्रप्रयोगः कथं करणीयः इति सम्यक् ज्ञातव्यमस्ति. सीता अपि एकत्र एकदा वदति, रामम् उद्दिश्य, वयं तत्र अयोध्याकाण्डे वा अरण्यकाण्डस्य प्रारम्भे वा अरण्यकाण्डस्य प्रारम्भे वयं पश्यामः, सीता वदति, भवान् त्वं सर्वदा शस्त्रं धृत्वा एव चलसि खलु. मुनिभिः सह सम्भाषणसमये राक्षसान् हनिष्यामि इति त्वम् उक्तवान् खलु. अस्माकं राक्षसैः सह कः वैरः वर्तते, वैरं किमपि नास्ति खलु, राक्षसाः किमर्थं हन्तव्याः इति सीता पृच्छति. प्रायः अस्मादृशानां कृते पृच्छति. तदानीं रामः सीता किम् एकं वाक्यं वदति, तदार्य कलुषा बुद्धिर्जायते शस्त्रसेवनात् इति वदति. शस्त्रसेवनात् यदि भवान् सर्वदा शस्त्रधारी भवति तदा किं भवति, भवतः मनः अपि कलुषितं भवति. तदार्य कलुषा बुद्धिर्जायते शस्त्रसेवनात् बुद्धिः कलुषा जायते इति सा वदति. तदानीं रामः तस्यै किं वक्तव्यमासीत्, धर्मः कः, क्षत्रियधर्मः कः इति वक्तव्यमासीत्. अत एव श्रीकृष्णः वदति, श्रीरामः वदति, किं तत्र क्षत्रियैर्धार्यते चापः, न अर्थशब्दो भवेद् इति. अत्र उत्तमं सम्भाषणं वर्तते द्वयोर्मध्ये. क्षत्रियैः धार्यते चापः, न अर्थशब्दो भवेत् इति. क्षत्रियः चापः इत्युक्ते खड्गं धरति चेत् अथवा धनुर्बाणान् धरति चेत् तत्र कस्मात् कारणात् इत्युक्ते दुष्टानां रक्षणार्थमेव, आर्तजनानां रक्षणार्थमेव शस्त्रभृता भवितव्यं क्षत्रियेण इति रामस्य सिद्धान्तः. रामस्य इति न, सर्वत्र धर्मः एवमस्ति. अतः यः शस्त्रभृत् भवति तेन धर्ममपि ज्ञातव्यं भवति. धर्मं ज्ञात्वा कथं प्रयोक्तव्यं, शक्तिः अथवा शस्त्रस्य प्रयोगः कथं करणीयः इति सम्यक् ज्ञात्वा
शस्त्रं वहति चेत् सः उत्तमः शस्त्रभृत्, न केवलं युद्धनिपुणता वर्तते इति न, युद्धनैपुण्यं बहुषु जनेषु वर्तते, शार्प् शूटर्स् बहवः भवन्ति, परन्तु कदा किं करणीयम् इति ज्ञातव्यं भवति. अत एव रामः शस्त्रभृताम्बरः, अत एव रामः अहं शस्त्र रामः शस्त्रभृताम् अहं शस्त्रभृतां सर्वेषां मध्ये अहं रामः. अनन्तरं च झषाणां मध्ये, झषः झषः इत्युक्ते जलचरजन्तुः अर्थात् मत्स्यमिति वदामः खलु, मत्स्यानां सर्वेषां मध्ये अहं मकरः. मकरस्य प्राधान्यं किमिति व्याख्याकरैः न सम्यक् न दृश्यते, प्रायः शिंशुमार नक्षत्राणां राशिः इति काचित् राशिः वर्तते, नक्षत्राणां राशिः शिशुमारचक्रमिति वदन्ति, तत् सा राशिः मकररूपेण दृश्यते इति कारणात् मकरस्य प्राधान्यम् इति केचन जनाः उक्तवन्तः. किं शिशुमारस्य प्राधान्यं किम् इत्युक्ते, तत् ध्रुवनक्षत्रं वर्तते खलु, तस्य अत्यन्तं सामीप्ये वर्तते इति, अत्यन्तं सामीप्ये वर्तते, अत एव तस्य प्राधान्यमिति केचन लिखितवन्तः, परन्तु सम्यक् न जानामि कस्मात् कारणात् शशाणां मध्ये मकरः इति श्रीकृष्णः वदति इति. एवमेव स्रोतसाम् अस्मि जाह्नवी, जाह्नवी इत्युक्ते जह्नुतनय, जह्नुतनय जह्नुमुनेः तनय, जाह्नवी इति वक्तव्यमिति पण्डिताः वदन्ति, परन्तु केचन जाह्नवी इत्यपि वदन्ति, परन्तु अहं जाह्नवी इत्येव मम अभ्यासः एवमस्ति. जह्नुमुनेः, जह्नुमुनिः इति कश्चन वर्तते खलु, तत्र यदा गङ्गा आकाशात् पतति, शम्भोः शिरसि पतति, अनन्तरं शम्भोः शिरस तत्र शिरसः भूमौ पतति, भूमौ पतति, अनन्तरं च अतिवेगेन गच्छति, अतिवेगेन गत्वा मार्गमध्ये किञ्चित् आश्रमान् इत्यादीन् सर्वान् उत्पाटयन्ती गच्छति. तदानीं कश्चन मुनिः तत्र आसीत्, तपः कुर्वन् आसीत् जह्नुमुनिः इति, तस्य आश्रमः अपि तत्र निष्कासितो भवति. तदानीं सः अत्यन्तं क्रुद्धो भूत्वा गङ्गां सर्वमपि सः पिबति, गङ्गां सर्वं पिबति, गङ्गा दृश्या भवति. अर्थात् यथार्थकथा कथा वा यदि कथं स्वीकर्तव्यमिति अहं न वक्तुं शक्नोमि, परन्तु कथा एवमस्ति, सः पिबति. अनन्तरं भगीरथस्य प्रार्थनेन सः श्रोत्रेन्द्रियात् तत् बहिः निस्सारयति, बहिः यदा निस्सारयति तदा श्रोत्रात् प्रवहति. अत एव जह्नुतनय, जह्नुमुनेः उत्पन्ना इति कारणात् जह्नुतनय जाह्नवी इत्यपि वदन्ति. एवं कथा वर्तते. एवं श्रोत गङ्गायाः प्राधान्यं किं, गङ्गायाः प्राधान्यं त्रिपथग इति तस्याः नाम वर्तते. त्रिपथग स्वर्गलोके अपि वर्तते, मनुष्यलोके अपि वर्तते, पाताललोके अपि वर्तते इति. पातालं प्रति गत्वा तत्र सगरपुत्रान् सर्वान् अपि तत्र तेषाम् उद्धरणं करोति खलु, अतः त्रिपथग इति नाम. एवमेव गङ्गाजलस्य प्राधान्यं वयं जानीमः, सर्वासु पूजासु अपि यदा वयं कलशस्थापनं कुर्मः प्रप्रथमं गङ्गायाः नाम एव स्वीक्रियते. गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु इति. अत्र कलशजलं वयं टेप् नालिका वर्तते खलु, गवर्नमेण्ट् नालिका वर्तते, ततः एव वयं जलं तत्र स्थापयामः. परन्तु तत्र अस्माकं भावना कीदृशी भवति, यादृशी भावना यत्र सिद्धिर्भवति तादृशी इति उक्तरीत्या अस्माकं भावना एवं भवति, गङ्गे हे गङ्गे अत्र आगच्छ, यमुने हे यमुने अत्र आगच्छ, अत्र सन्निधिं कुरु, गोदावरी हे गोदावरी अत्र सन्निधिं कुरु, हे कावेरी नर्मदे नर्मदे सिन्धु कावेरी हे सिन्धु अत्र आगच्छ इत्येवं सर्वान् सर्वाः पवित्रनदीः अत्र आहूताः भवन्ति. एवम् अस्माकं भावना वर्तते. गङ्गाजललवकणिका पीता इति तत्र शङ्कराचार्याणां वचनमपि वर्तते. भगवद्गीता किञ्चिदधीत गङ्गाजललवकणिका पीता इति, गङ्गा इति अत्यन्त पवित्रं जलम् इति, गङ्गानद्याः जलम् अत्यन्तं पवित्रजलम् इति, ये ये जनाः तत्र काशीं प्रति गच्छन्ति तत्र गङ्गाजलमपि
आनयन्ति। एवं गङ्गा गङ्गायाः एवं तत्र किं पवित्रता तत्र दृश्यते। अनन्तरं श्लोकं पठतु श्रीनिवास। सर्गाणाम् आदिरन्तश्च सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम्। उत्तमं। सर्गाणाम् आदिः अन्तः च, सर्गाणाम् आदिः अन्तः च मध्यं च एव अहम् अर्जुन। हे अर्जुन, अहं सर्गाणां, सर्ग इत्युक्ते सृष्टि, सृष्टि सृष्टीनां भूतानां भौतिकानां च, भूतसृष्टिः भौतिकसृष्टिः इति इदानीमेव मया उक्तं खलु। भूतसृष्टिः पञ्चभूतानां सृष्टिः, भौतिकानाम् इत्युक्ते भूतेभ्यः जातानि भौतिकानि, अर्थात् सर्वे प्राणिनः इति। सर्गाणाम् एवं सर्गाणाम् इत्युक्ते भूतभौतिकसृष्टिः इति व्याख्याकाराः लिखितवन्तः। कस्मात् कारणात् इत्युक्ते भूतानां विषये पूर्वम् उक्तमासीत् अहम् आदिश्च मध्यं च भूतानामन्त एव च इति। अष्ट कुत्र कस्मिन् श्लोके, विंशतितमश्लोके वा, विंशतितमश्लोके अहं भूतानाम् आदिरन्तश्च, अहम् आदिश्च मध्यं च भूतानाम् इति उक्तवान्। अत्र सर्गाणाम् आदिरन्तश्च इति, भूतानाम् आदिः अन्तः अहम् इति पूर्वं सर्वेषां प्राणिनां विषये उक्तवान्। इदानीं न केवलं सर्वेषां न केवलं सर्वे प्राणिनः, अपि तु भूतानि अपि, सर्वाणि अपि, सर्वा सृष्टिः अत्र स्वीकर्तव्या इति। सृष्टीनाम् अनेके अनेकाः सृष्टयः इत्यपि वयं जानीमः खलु। एका सृष्टिः, तत्र सृष्टेः किं सृष्टिस्थितिलयः जायन्ते, लयाः भवन्ति। अनन्तरम् अनन्तरसृष्टिः आगच्छति, अनन्तरम् अनन्तः अनन्तरसृष्टिः आगच्छति। एवं सृष्टीनां तत्र किं तत्र सृष्टीनामपि प्रवाहः वर्तते, एवं खलु। अतः अत्र भूतानि भौतिकानि सर्वाण्यपि अत्र स्वीकर्तव्यानि। तेषाम् आदिः अन्तश्च, अर्थात् उत्पत्ति लय स्थिति लयः सर्वे अपि अहमेव, अर्थात् मयि एव, परमात्मनि एव ते सर्वे जायन्ते इति। परमात्मनि एव, परमात्मा इत्युक्ते यदि वयं परमात्मा शब्देन शुद्धज्ञ सत्यं ज्ञानमनन्तं ब्रह्म इति स्वीकुर्मः चेत्, तस्मिन्नेव मायावशात् इदं सर्वं जगत् प्रकाशते इति खलु अस्माकं सिद्धान्तः। अत एव भूतानाम् आदिः अन्तः स्थितिः सर्वाण्यपि तत्रैव तस्मिन् परमात्मनि एव भवन्ति, तस्मिन् परब्रह्मणि एव भवन्ति इति विषयः। अनन्तरञ्च अत्यन्तम् उत्तमः विषयः अध्यात्मविद्या विद्यानां, सर्वासां विद्यानां मध्ये अनेकाः विद्यास्सन्ति। अनेकाः विद्याः इत्युक्ते आधुनिकशास्त्रे गणितशास्त्रं वा, भौतिकशास्त्रं वा, रसायनशास्त्रं वा, जीवशास्त्रं वा, अनेकाः अनेकानि शास्त्राणि सन्ति, अनेकाः विद्याः सन्ति, एवमेव अन्याः विद्याः अपि सन्ति। तासु सर्वासु विद्यासु अहम् अध्यात्मविद्या, को भेदः? सर्वासु अन्यविद्यासु तत्र किं परीक्ष्यते? बाह्यप्रपञ्चमेव परीक्ष्यते, यद्यद् प्रपञ्चः एव परीक्ष्यते, यद्यत् बाह्यप्रपञ्चे वर्तते तस्यैव परीक्षां कुर्मः। कश्चित् शास्त्रज्ञः फ्लवर् स्वीकृत्य, फ्लवर् तस्य रूपं किं भवति, तस्य निर्माणं कथं, तत्र अणोः निर्माणं कथमस्ति इत्यादि विषयान् सः परीक्षति। तत्र गन्धः कुत्र आगतः इति परीक्षां करोति। कश्चित् अन्यः अन्यत् किमपि जन्तुं स्वीकृत्य तत्र जन्तोः परीक्षां करोति, काकस्य कति वा दन्ताः इति, उक्तरीत्या काकस्य कति दन्तास्सन्ति इति तत्र परीक्षां करोति, अथवा अन्यां परीक्षां करोति। सर्वत्रापि अन्यासु सर्वासु विद्यासु बाह्यवस्तूनामेव अथवा बाह्यविषयाणामेव परीक्षा क्रियते, केवलम् अध्यात्मविद्यायामेव। अध्यात्मविद्या, अधि अध्यात्म इत्युक्ते आत्मनि इति अध्यात्मं खलु, आत्मनि अधि आत्म, अर्थात् अध्यात्मम् इत्युक्ते आत्मनि, अर्थात् अहं सर्वेषां परीक्षकः, परन्तु मम स्वरूपं किं? परीक्षकस्य परीक्षणं, परीक्षकः अहमेव, परीक्षकः इत्युक्ते अहमेव, अहं सर्वान् विषयान् सर्वेषां विषयाणां परीक्षणं करोमि, परन्तु अहं मम परीक्षा कः करोति? यदि मम साधनानि उत्तमानि वा न वा इति कथम् अहं जानामि?
अतः परीक्षकस्य परीक्षणं यदा क्रियते तदानीं सा विद्या अध्यात्मविद्या भवति। एवमेव माध्यम अन्यः मार्गः नास्ति। अस्माकं सृष्टिः कथं जाता इति वा सृष्टिः कथं जाता इति कथं वक्तुं शक्नुमः यदि आत्मविषयकं चिन्तनं न कुर्मः। मम समीपे कानि साधनानि सन्ति इति वा अहं यदि परीक्षां न करोमि। अत एव वयं वेदान्तशास्त्रे तदेव पश्यामः। वेदान्तशास्त्रे भृगुः पितरं प्रति गच्छति, अधीहि भगवो ब्रह्मेति, ओ हे भगवन् ब्रह्मविषये किञ्चित् वद इति। तदानीं पिता किं वदति? त्वया एव विचारः करणीयः, अहं वक्तुं साक्षात् अयम् इदं ब्रह्म इति शृङ्गग्राहिकया इति इडियं वर्तते खलु। शृङ्गग्राहिकया इत्युक्ते एतदेव इदं शृङ्गं गृहीत्वा कस्यचित् जन्तोः शृङ्गं गृहीत्वा इदम् एतत् इति तत्र सूचनां कुर्मः। एवं शृङ्गग्राहिकया न वक्तुं शक्यते इदमेव ब्रह्म इति। त्वया एव विचारः करणीयः, तव समीपे किं वर्तते? तव समीपे एक कश्चित् अन्नमयकोशः वर्तते, प्राणमयकोशः, मनोमयकोशः, विज्ञानमयकोशः इत्यादीनि सर्वाणि सन्ति। प्राणशक्तिः अपि वर्तते। अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तपसा ब्रह्मविजिज्ञासस्व इति पिता वदति। अत एव सः तपः करोति। तपः इत्युक्ते चिन्तनम्, आत्मविषयकं चिन्तनं कृत्वा शनैः शनैः नेति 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 नाट् दिस् नाट् दिस् नाट् दिस् इति रूपेण सः आत्मस्वरूपं जानाति। एवं वयम् अत्र पश्यामः। अतः अध्यात्मविद्या एव सा एव विद्या, सा एव भगवतः विभूतिः इति। भगवतः विभूतिः इत्युक्ते अध्यात्मविद्या एव। तत्र वयम् इदानीम् अध्यात्मविद्या विषये एव वयम् अस्माकं चर्चा अस्ति खलु। अतः वयमपि पुण्यात्मानः इति मन्तव्यमस्ति। एवम् अनन्तरञ्च वादः प्रवदताम् अहम्। प्रवदताम्, प्रवदन्, प्रवक्ता, प्रवक्ता इति शब्दस्य अर्थः प्रवदन्, सः वदति किञ्चित्, वादं करोति। अयं मम सिद्धान्तः, अयं मम सिद्धान्तः इति अनेके जनाः स्वीयसिद्धान्तान् अस्माकं पुरतः उपस्थापयन्ति खलु। ते सर्वेपि प्रवक्तारः एव। एवं तेषां मध्ये वादः, अत्र शास्त्रे इत्युक्ते न्यायशास्त्रे त्रयः शब्दास्सन्ति, वादः, जल्पः, वितण्डा इति। वादः, जल्पः, वितण्डा इति। अत्र वयं पश्यामः बहु टी वि माध्यमेषु वयं पश्यामः, 9 o'clock 9 PM यदि वयं टी वि पश्यामः, आङ्ग्लमाध्यमेन टी वीं पश्यामः चेत् तत्र जल्पः, वितण्डः इत्यादि एव तत्र दृश्यन्ते। जल्पः शब्दस्य अर्थः कः इत्युक्ते पक्षद्वयं वर्तते इति चिन्तयन्तु। पक्षद्वयं वा, पक्षत्रयं वा, पक्षचतुष्टयं वा, अनेके पक्षाः भवन्ति। स्वपक्षस्य स्थापनमेव तत्र उद्देशः वर्तते, अन्यपक्षाणां निरासनम्। अन्यपक्षाण तस्य कश्चित् किं वदति, सः किमपि वदति, तत्र किमपि सत्यं वर्तते वा न वा इति परीक्षां न करोमि। तत्र तस्य वादे किमपि सत्यं वर्तते वा न वा इति अहं न पश्यामि, केवलं तस्य खण्डनमेव करोमि। यदि एवं करोमि चेत् स्वपक्षस्थापनमेव तत्र उद्देशः, परपक्षस्य निर्मूलनं। परपक्षे किं यदि सत्यं भवति चेदपि न शृणोमि। एवं भवति चेत् सः जल्पः इति उच्यते। परन्तु केचन जनाः किं भवन्ति, स्वपक्षमपि न भवन्ति, स्वपक्षः अपि न भवति, स्वपक्षे सिद्धान्तः अपि न भवति, परन्तु सर्वेषामपि खण्डनं कुर्वन्ति, तेषां सिद्धान्तः किमपि न भवति। तादृशं भाषणं वितण्डा इति कथ्यते। वितण्डावादः इति कदा कदा वयं शृणुमः। वितण्डावादः इति न वक्तव्यं, वितण्डा इत्येव। जल्पः इत्युक्ते स्वपक्षस्थापनं, परपक्षस्य निर्मूलनम्। अत्र वितण्डावादे स्वपक्षः अपि न भवति, परन्तु स्वपक्ष अत्र व्याख्याकाराः लिखितवन्तः स्वपक्षस्थापनाहीना विजिगीषु कथा विदण्ड। विजिगीषु इत्युक्ते जेतुम् इच्छा विजिगीषा खलु, जेतुम् इच्छा विजिगीषा। मया वा अत्र आर्ग्युमेण्ट् मध्ये जयः प्राप्तव्यः, एवं चिन्तनं भवति। सा तादृशं किं तत्र भाषणं यद्भवति तत् वितण्ड इति कथ्यते। जल्पे स्वपक्षः वर्तते, स्वपक्षस्थापनं
वञ्चनेन वा कुतर्केण वा कथं वा कथं वा तत्र नीलकण्ठदीक्षित इति कश्चित् कविः आसीत्, कलिविडम्बनशतकम् इति किमपि शतकं लिखितवान् प्रायः अष्टादश शताब्द समये आसीत् इति मन्ये नीलकण्ठदीक्षितः इति. अत्र भारतस्य व्याख्याकारः अन्यः इति पण्डिताः वदन्ति, अहं न जाने भारतस्य व्याख्याकारः तस्मात् अर्वाचीनः इति, अर्वाचीनः न प्राचीनः, नीलकण्ठ दीक्षितात् प्राचीनः नीलकण्ठः यः महाभारतस्य व्याख्याकारः वर्तते. अत्र नीलकण्ठमहाशयः लिखति वाद कलियुगे कथं भवति इत्युक्ते उच्चैर् उद्घोष्य जेतव्यम्. यदि कदाचित् वादः प्रचलति डिबेट्, वादः इत्युक्ते डिबेट् प्रचलति, उच्चैः उद्घोष्य, उच्चैः उद्घोष्य जेतव्यं, मध्यस्थश्चेत् अपण्डितः. मध्यस्थः कश्चित् वर्तते खलु, मध्यस्थः इत्युक्ते यथा टी वि मध्ये तत्र एङ्कर् वर्तते, एङ्कर् एव मध्यस्थः. यदि मध्यस्थः अपण्डितश्चेत् उच्चैः उद्घोष्य जेतव्यं. पण्डितो यदि वर्तेत, यदि पश्चिपण्डि मध्यस्थः पण्डितः भवति तदानीं पण्डितो यदि वर्तेत पक्षपातो अधिरोप्यतामिति, सः पक्षपाती, मम वचनं न शृणोषि त्वं, त्वं पक्षपाती इति तत्र पक्षपति पक्षपाती इति आरोप्य बहिः आगन्तव्यमिति, एवं कलिकाले भवति इति. परन्तु सम्यक् वादः इत्युक्ते कः, कः अर्थः? वादः इत्युक्ते पक्ष तत्र कश्चित् निर्वचनं वर्तते, पक्षप्रतिपक्षपरिग्रहः इति. स्वपक्षस्य प्रपक्ष अत्र सत्यनिष्ठा भवति. यदा तत्र केचन जनाः तत्र एकस्मिन् प्रदेशे तत्र उपविश्य अस्मिन् विषये सत्य तत्त्वं किं, तस्य वस्तु तत्त्वं किं, वस्तुनः अत्र विषये सत्यं किम् इति यदा चर्चा भवति. उदाहरणतया आङ्ग्लभाषायां वयम् इदानीं ब्रेन् स्ट्रामिङ्ग् इति वदामः, ब्रेन् स्ट्रामिङ्ग् डिस्कशन् इति. कस्मिंश्चित् विषये किम् उत्तमं, कः उत्तमः मार्गः, अथवा अत्र किं करणीयं, सत्यं किम् इति, तत्र सत्यं ज्ञानं ज्ञातव्यम् इति इत्यत्र निष्ठा भवति. सत्यं ज्ञातव्यम् इत्यत्र तेषां चिन्तनं भवति. अतः यदि स्वपक्षे केचित् दोषाः सन्ति चेत् अङ्गीकुर्वन्ति, स्वपक्षे कश्चित् दोषः वर्तते चेत् सम्यक्, परपक्षे किञ्चित् तत्र साधुता दृश्यते चेत् परपक्षः स्वीक्रियते. एवं स्वपक्षः तत्र स्थापनीयः, परपक्षः खण्डनीयः इति न भवति. परपक्षः स्वपक्षः अपि तत्र उपस्थाप्यते, परपक्षः अपि स्वीक्रियते, तत्र सत्यं किम् इति तत्र किं शुद्धबुद्ध्या तत्र मम वादः एव उत्तमः इति तत्र तत्र ईगो अहङ्कारः न भवति. एवं यत्र सत्यनिष्ठा भवति तत् तादृशः भाषणं, तादृशं भाषणं, तच्चिन्तनम् अथवा भाषणं वादः इति कथ्यते. वादः वस्तुतत्त्वनिर्णयार्थमेव, वस्तुतत्त्वनिर्णयार्थं यत् भवति तत्. अत्र मधुसूदनसरस्वत्याः व्याख्या अपि उत्तमा वर्तते. मधुसूदनसरस्वतिः एवमेव लिखन्ति ते स्वपक्षस्थापनाधीनाः अभियुक्तं प्रमाणतर्कसाधनोपालम्भाः ऋषिकेषु तथा वादसंरक्षणार्थं ऋषिकेषु कथे जल्पण्डे संरक्षणार्थं जल्पवितण्डे किञ्चिदिव प्रौढभाषायां वर्तते. अत्र मया तत्र किञ्चित् सुलभभाषायाम् उक्तं, तत्र किञ्चिदिव किञ्चिदिव प्रौढभाषा वर्तते अत्र. परपक्षो दूष्यते इति जल्पे वितण्डायां च समानः, तत्र वितण्डायाम् एकेन स्वपक्षः स्थाप्यते एव, अन्येन च सः दूष्यते एव. जल्पे तु उभाभ्यामपि स्वपक्षः स्थाप्यते, उभाभ्यामपि परपक्षो दूष्यते इति विशेषः. एवम् अत्र सुलभभाषया मया उक्तमासीत्, यत्र स्वपक्षः परपक्षः द्वौ अपि द्वयोः अपि परिग्रहः, द्वयोः अपि तत्र परिग्रहः कृत्वा यदा सत्यस्य निर्णयं भवति अथवा वस्तुतत्त्वस्य निर्णयो भवति सः वादः. स्वपक्षस्थापने एव मम बुद्धिः वर्तते चेत् जल्पः इति, स्वपक्षः न अपि न भवति, तूष्णीं सर्वेषां पक्षाणां खण्डनं भवति चेत्
सः सः वितण्ड इति तत्र विषयः. अतः वादः इत्युक्ते सत्यनिष्ठा यत्र वर्तते स तत्रैव स एव भगवतः स्वरूपं, किं भगवतः स्वरूपमिति वा भगवतः विभूतिः इति वा वक्तव्यः. भगवतः विभूति कुत्र वर्तते इत्युक्ते वादः एव भगवत्स्वरूपः इति. एवम् अत्र समयः, ओ समयः अतीतः, षट् निमेषाः उपरि गतः. अतः अनन्तरश्लोकम् अनन्तरकक्षायां वयं स्वीकुर्मः. अत्रापि किञ्चित् जल्पः वितण्ड आसीत् इति मन्ये अस्माकम् इदानीम् अस्माकम् अध्यापने अपि. ओके, कश्चित् प्रश्नः वर्तते वा श्रीनिवास? धन्यवादः आचार्य, प्रश्नः न सन्ति. तर्हि अत्र विरामः. हरिः ओम् तत्सत्.